हरि ओम। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सर्वेस्वारं भगारेषु त्रयस्त्रिभुवनेश्वराः देवार्थसम्पुनां सिद्धि वन्दे सारजनार्दन। याज्ञवैक्यं मुनि श्रेष्ठं दृष्टं हरिहरप्रभः जितेन्द्रियं जितक्रोध सदा ध्यानपरायणौ आनन्दं निलयं वन्दे योगानन्दमुनीश्वरम्। वेदान्तवेद्यं सकलागमैक्यं दया सुधासिन्धुरनन्तरोपम् श्रीयाज्ञवैक्यं परिपूर्णचन्द्र सरस्वतीरभिशुक्रो बृहस्पति पञ्चैतानि पञ्चदशो पञ्चदशोऽध्यायः। श्रीपुरुषोत्तमयोगः। श्रीभगवानुवाच ॐ गतेन। हरी बोला, हरी हरी बोला, हरी हरी बोला। अस्मत्थमेनं शिविरोढमूलमसङ्गशस्त्रेण दुरेण चित्वा तथा पदं तत्परिमाणिकाद्यं यस्मिन् भूयः तमेव चाद्यं पुरुषं प्रपद्ये तथा प्रवृत्ति प्रसुता पुराणे परमानमोहाजितसङ्गदोषा अध्यात्मविद्याविनिवृत्तकामः वन्दे पारुनिवर्तन्ते तद्धामं परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः। मनसष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति ऋषुवा प्रजुवात्मति स्मरः गृहीत्वैतानि संयाति वायुगन्धादिवासयात् श्लोकं चक्षुस्पर्शनं च रसनं ध्यानमेव च अविष्टाय मनश्चाय विषयानुपसेवते उत्क्रामन्तश्च। ଆଜ୍ଞା, ଜୟ ଜଗନ୍ନାଥ। ହରି ବୋଲ। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ।